हरस्तिष्ठत् बाह्वोरिन्द्रस्तिष्ठत् जठरे अग्निस्तिष्ठत् हृदये शिवस्तिष्ठत् कण्ठे वसवस्तिष्ठन्तु वक्त्रे सरस्वती तिष्ठत् नासिकयोर्वायुस्तिष्ठत् नयनयोश्चन्द्रादित्यौ तिष्ठेताम् कर्णयोरश्विनौ तिष्ठेताम् ललाटे रुद्रास्तिष्ठन्तु मूर्ध्यादित्यास्तिष्ठन्तु शिरसि महादेवस्तिष्ठत् शिखायां वामदेवस्तिष्ठत् पृष्ठे पिनाकी तिष्ठत् पुरतः शूली तिष्ठत् पार्श्वयोः शिवाशङ्करौ तिष्ठेताम् सर्वतो वायुस्तिष्ठत् ततो बहिः सर्वतोऽग्निज्वालामाला परिवृतास्तिष्ठन्तु सर्वे शृङ्गेषु सर्वा देवता यथास्थानं तिष्ठन्तु मागुं रक्षन्तु यजमानगुं रक्षन्तु ॐ अग्निर्मे वाचश्रितः वाक्हृदये हृदयं मयि अमृते अमृतं ब्रह्मणि वायुर्मे प्राणे स्थितः प्राणो हृदये हृदयं मयि अमृते अमृतं ब्रह्मणि सूर्या मे चक्षुरुस्थितः चक्षुर्हृदये हृदयं मयि अमृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि स्थितः मनो हृदये हृदयं मयि अमृते अमृतं ब्रह्मणि दिशा मे श्रोत्रे स्थितोः श्रोत्रगुं हृदये हृदयं मयि अमृते अमृतं ब्रह्मणि आपो मे रेतधिष्ठितोः रेतो हृदये हृदयं मयि अमृते अमृतं ब्रह्मणि पृथिवी मे शरीरे स्थिता शरीरगुं हृदये हृदयं मयि अमृते अमृतं ब्रह्मणि ओषधिवनस्पतयो मे लोमसुर्षिताः लोमानि हृदये